श्री सरस्वती श्रीसरस्वतीस्तोत्रं या कुन्देन्दुतुषारिहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा पूजिता श्या पातु सरस्वती भगवती निहसे सजाड्यापः दोर्भिर्युक्ता चतुर्भिः स्फटिकमणिनिभये रक्षमालां दधानां हस्तेनेकेन पद्मं शितमपि च शुकं पुस्तकं चापरेणा भाषां कुन्देन्दुशङ्खस्फटिकमणिनिभां भाषमानां समानां। श्या वाग्देवते वाग्देवतेयं निवसतु वदने सर्वदा सुप्रसन्ना सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा सरस्वती नमस्तुभ्यं सर्वदेवी नमो नमः शान्तरूपे शशिधरे सर्वयोगे नमो नमः नित्यानन्दे निराधारे निष्कलाये नमो नमः विद्याधरे विशालाक्षि शुद्धज्ञाने नमो नमः शुद्धस्फटिकरूपाये सूक्ष्मरूपे नमो नमः शब्दब्रह्मी चतुर्हस्ते सर्वसिद्धे नमो नमः मुक्तालङ्कृतसर्वाङ्गे मूलाधारे नमो नमः मूलमन्त्रस्वरूपाये मूलशक्त्यै नमो नमः मनोन्मयी महाभोगे वागीश्वरे नमो नमः वैराग्यै वरदहस्तायै वरदायै नमो नमः वेदायै वेदरूपायै वेदान्तायै नमो नमः गुणदोषविवर्जन्यै गुणद्विप्तै नमो नमः सर्वज्ञाने सदानन्दे सर्वरूपे नमो नमः सम्पन्नायै कुमार्यै च सर्वज्ञैतै नमो नमः योगनार्यम् उमादेव्ये योगानन्दे नमो नमः दिव्यज्ञानित्रनेत्रायै दिव्यमूर्ते नमो नमः अर्धचन्द्रजटाधारी चन्द्रबिम्बे नमो नमः चन्द्रादित्यजटाधारी चन्द्रबिम्बे नमो नमः अणुरूपे महारूपे विश्वरूपे नमो नमः अणिमाद्याष्टसिद्धायै आनन्दायै नमो नमः ज्ञानविज्ञानरूपायै ज्ञानमूर्ते नमो नमः नानाशास्त्रस्वरूपायै नानारूपे नमो नमः पद्मजा पद्मवंसा च पद्मरूपे पद्म नमो नमः परमष्टे परामूर्ते नमस्ते पापनाशिनि महादेव्ये महाकाल्ये महालक्ष्म्यै नमो नमः महा। ब्रह्मविष्णुशिवायै च ब्रह्मनार्यै नमो नमः कमलाकरपुष्पा च कामरूपे नमो नमः कपाली कर्मदीप्तायै कर्मदायै नमो नमः सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा सरस्वती नमस्तुभ्यं सर्वदेवी नमो नमः शान्तरूपे शशिधरे सर्वयोगे नमो नमः नित्यानन्दे निराधारे निष्कलायै नमो नमः विद्याधरे विशालाक्षि शुद्धज्ञाने नमो नमः शुद्धस्फटिकरूपाये सूक्ष्मरूपे नमो नमः शब्दब्रह्मी चतुर्हस्ते सर्वसिद्धे नमो नमः मुक्तालङ्कृतसर्वाङ्गै मूलाधारे नमो नमः मूलमन्त्रस्वरूपाये मूलशक्त्यै नमो नमः मनोन्मयी महाभोगे वागीश्वरे नमो नमः वैराग्यै वरदहस्तायै वरदायै नमो नमः वेदायै वेदरूपायै वेदान्तायै नमो नमः गुणदोषविवर्जिन्यै गुणद्विप्तै नमो नमः सर्वज्ञाने सदानन्दे सर्वरूपे नमो नमः सम्पन्नायै कुमार्यै च सर्वज्ञैतै नमो नमः योगनार्यम् उमादेव्ये योगानन्दे नमो नमः दिव्यज्ञानित्रनेत्रायै दिव्यमूर्ते नमो नमः अर्धचन्द्रजटाधारी चन्द्रबिम्बे नमो नमः चन्द्रादित्यजटाधारी चन्द्रबिम्बे नमो नमः महा। अणुरूपे महारूपे विश्वरूपे नमो नमः अणिमाद्याष्टसिद्धायै आनन्दायै नमो नमः ज्ञानविज्ञानरूपाये ज्ञानमूर्ते नमो नमः नानाशास्त्रस्वरूपाये नानारूपे नमो नमः पद्मजा पद्मवंसा च पद्मरूपे नमो नमः परमष्टे परामूर्ते नमस्ते पापनाशिनि महादेव्ये महाकाल्ये महालक्ष्म्यै नमो नमः ब्रह्मविष्णुशिवायै च ब्रह्मनार्यै नमो नमः कमलाकरपुष्पा च कामरूपे नमो नमः कपाली कर्मदीप्तायै कर्म नमो नमः सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा सरस्वती नमस्तुभ्यं सर्वदेवी नमो नमः शान्तरूपे शशिधरे सर्वयोगे नमो नमः नित्यानन्दे निराधारे निष्कलायै नमो नमः विद्याधरे विशालाक्षि शुद्धज्ञाने नमो नमः शुद्धस्फटिकरूपायै सूक्ष्मरूपे नमो नमः शब्दब्रह्मी चतुर्हस्ते सर्वसिद्धे नमो नमः मुक्तालङ्कृतसर्वाङ्गे मूलाधारे नमो नमः मूलमन्त्रस्वरूपायै मूलशक्त्यै नमो नमः मनोन्मयी महाभोगे वागीश्वरे नमो नमः वैराग्यै वरदहस्तायै वरदायै नमो नमः वेदायै वेदरूपायै वेदान्तायै नमो नमः गुणदोषविवर्जन्यै गुणदीप्तै नमो नमः सर्वज्ञाने सदानन्दे सर्वरूपे नमो नमः सम्पन्नायै कुमार्यै च सर्वज्ञेयते नमो नमः योगनार्यम् उमादेव्यै योगानन्दे नमो नमः दिव्यज्ञानित्रनेत्रायै दिव्यमूर्ते नमो नमः अर्धचन्द्रजटाधारी चन्द्रबिम्बे नमो नमः चन्द्रादित्यजटाधारी चन्द्रबिम्बे नमो नमः अणुरूपे महारूपे विश्वरूपे नमो नमः अणिमाद्याष्टसिद्धायै आनन्दायै नमो नमः ज्ञानविज्ञानरूपायै ज्ञानमूर्ते नमो नमः नानाशास्त्रस्वरूपायै नानारूपे नमो नमः पद्मजा पद्मवंसा च पद्मरूपे नमो नमः परमष्ट्यै परामूर्ते नमस्ते पापनाशिनि महादेव्ये महाकाल्ये महालक्ष्म्यै नमो नमः ब्रह्मविष्णुशिवायै च ब्रह्मनार्यै नमो नमः कमलाकरपुष्पा च कामरूपे नमो नमः कपाली कर्मदीप्तायै कर्मदाय्यै नमो नमः सायं प्रातः पठेन्नित्यं षड्मासासिद्धिरुच्यते चोरव्याघ्रभयं नास्ति पठतां शृण्वतामपि इत्थं सरस्वतीस्तोत्रम् अगस्तमुनिवाचकं सर्वसिद्धिकरं नृणां सर्वपापप्रणाशनम्